नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिः युगधारिणे नमः। महोदये, भवत्याः स्वागतं करोमि। नमस्कारः। सर्वप्रथमं प्रष्टुमिच्छामि, स्वीडन् देशीया भवति, तत्र सर्वप्रथमं भारतविषये अथ च संस्कृतविषये भवती कदा श्रुतवती? बाल्यकालतः मम सङ्गीते बहु रुचिः आसीत्। तदनन्तरं विद्यालये अपि सङ्गीतं पठितवती, पश्चिमस्य शास्त्रीयसङ्गीतम् इति। तस्मिन् समये एकया महिलया सह सम्पर्कम् अभवत्। सा माम् एकं ध्यानशिबिरम् आनीतवती। तत्र जीवने प्रथमवारं एतादृशाः जनाः दृष्टवती ये शान्तिरूपेण उपवेश्य ओंकारस्य उच्चारणं कुर्वन्ति। अतः प्रथमं शब्दं यत् श्रुतवती संस्कृतेन तत् ओंकारनादम् आसीत्। तत्र स्वीडन् देशे तु संस्कृतपठनव्यवस्था तथा नास्ति, संस्कृतपरिवेशः नास्ति। संस्कृतपठने, संस्कृताध्ययने तत्र समस्याः आगताः स्युः, आचार्याः तत्र न स्युः प्रायः। तत्र भवती कथं कार्यं कृतवती, कथम् अध्ययनं कृतवती? ओंकारनादं श्रुत्वा मम जीवने बहूनि परिवर्तनानि आगतानि। यथा अधिकम् आनन्दिता आसम्, दुःखेषु अपि शान्तिम् अनुभवितुं शक्नोमि। अतः मन्त्रेषु, श्लोकेषु मम विश्वासः अभवत्। संस्कृतं पठनीयम् इति इच्छा आसीत्, अतः भारतम् एव गन्तव्यम् आसीत्। यतः तत्र आचार्याः न सन्ति। मम आयुः 21 आसीत् यदा गङ्गोत्रीक्षेत्रं गतवती अध्ययनार्थम्। तत्र कोऽपि उक्तवान् संस्कृतभारती एकं संस्थानं वर्तते, ते सम्भाषणं पाठयन्ति। अतः बेङ्गलूरुं गतवती। तत्र 6 संस्कृतशिक्षां प्राप्तवती। यथा भवती उक्तवती अध्यात्मविषये भवत्याः रुचिः वर्तते, तर्हि अध्यात्मविषयाः अध्येतुं श्लोकानां वा अध्ययनार्थं भवती संस्कृतभाषामेव किमर्थं चितवती? सत्यम्, अनुवादाः बहवः सन्ति ये अनुवादं कुर्वन्ति, PhD स्कालर्स् अपि सन्ति। परन्तु यदि अध्यात्मक्षेत्रे तेषाम् अनुभूति नास्ति तर्हि केवल स्पेक्युलेशन्स् भवति तेषां। यथा उपनिषदः प्रायः स्यात् एवं वदति अथवा एवं वदति। परन्तु यस्य अध्यात्मक्षेत्रे अनुभूति वर्तते, अहम् आत्मा अस्मि इति, सः ग्रन्थानाम् अर्थः सम्यक् रूपेण अवगन्तुं शक्नोति। अतः अनुवादाः समीचीनाः सन्ति, परन्तु तथापि संस्कृतभाषया पठितुम् इष्टवती। संस्कृतभाषा यदि उच्चारणं कुर्मः तदा तस्य दिव्यकम्पनं वर्तते, अस्माकं शुद्धीकरणं भवति, वातावरणस्य शुद्धीकरणम् अपि भवति। भवती तत्र स्वीडन् देशे एकस्मिन् चिकित्सालये धात्रीरूपेण अपि कार्यं करोति। तत् कर्मणि संस्कृतस्य भारतीयपरम्पराणां वा कश्चन योगदानः विद्यते? निश्चयेन महोदयः। यथा तत्र ये मेडिकल स्टाफ सन्ति ते परस्परं लेक्चर सेमिनार्स इत्यादि दास्यन्ति, दे वांट टू बी अपडेटेड। तदा मम प्रयत्नं वर्तते यत् तत्र संस्कृतं योजयामि मध्ये मध्ये। यथा संस्कृतभाषा केवलं भाषा न, जीवनशैली अपि वर्तते, चिन्तनं, व्यवहारः च। अतः वी केन् सी दट् दि मोस्ट मेजोरिटी ऑफ दि डिजीजेस आर ड्यू टू स्ट्रेस। We can see a lot of modern scientific studies which are made, where they put electrodes on the head. They measure that people who talk Sanskrit or practice meditation, positive thinking, they have a greater release of dopamine and hormones like endorphin, adrenaline, which makes us more happy and content in life. So, tatra chikitsalaye bhavati
याः अन्याः तत्र धात्र्यः भवन्ति तासां कृतेपि संस्कृत श्लोकानां पारायणं कारयति. सत्यं ते उक्तवन्तः अपि यत् अधिकं शान्तिम् अनुभवामः, आनन्दम् अनुभवामः. बहु समीचीनं. भवती शास्त्रीयं सङ्गीतम् अपि पठितवती, कृपया एकं स्वकीयं प्रियं पद्यं श्रावयतु. एकं सूर्यमण्डलं स्तोत्रं वर्तते. नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाकान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः. यद्यपि भारतं देवभूमिः, ऋषिभूमिः, तथापि भवद्दृष्ट्या अत्र किं वैशिष्ट्यम्? ईश्वरः तु सर्वत्र अस्ति, परन्तु तथापि केषुचित् स्थानेषु अधिकं पवित्रकम्पनं वर्तते. अत्र भारते ऋषिमुनिजनाः बहु तपस्या अपि कृतवन्तः, अतः सकारात्मक ऊर्जा अधिकं वर्तते. अत्र जनानां मध्ये अपि स्नेह मित्रता अधिकं वर्तते. कस्यचित् गृहे गच्छति चेत् अतिथिदेवो भावः वदन्ति खलु. अस्तु महोदये, अस्माभिः सह संवादार्थम् अहं वार्तावली पक्षतः धन्यवादान् व्याहरामि. नमस्कारः. ओ नमस्कारः.